श्री गणेशाय नमः। अथ श्री शनि वज्रपंजर कवचां विनियोगः। ओम अस्य श्री शनैश्चर वज्रपंजर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः। श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः। श्री कश्यप ऋषये नमः। शिरसि अनुष्टुप् छन्दसे नमः। मुखे श्री शनैश्चर देवतायै नमः। हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः। सर्वांगे ध्यानम्। नीलांबरो नीलवपुः किरीटी गृद्धस्थितस्त्राशकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद् वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ओम श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरू ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। अथ श्री हनुमद् अष्टकम्। विलोभनीयशेखरं महाप्रतापि वानरं त्रिलोकभक्तरञ्जनं भजे समीरनन्दनं। जगज्जनार्चितार्चितं जगज्जनानुमोदितं पुरारिनाम जापकं नमामि रामसेवकं। विखण्डितं त्रिपातकं समीरणात्मजातकं विभीषणादिमण्डितं नमामि राममण्डितं। कपीसयोगकारकं नखायुधारिघातकं निशाचरादिमारकं नमामि सामगायकं। यशोवितानधारिणं प्रचण्डरौद्रलोचनं समस्तकष्टमोचनं नमामि वायुनन्दनं। पिशङ्गपुच्छसुन्दरं गदास्त्रधारि वानरं जितेन्द्रियादिवन्दितं नमामि रामपालितं। महासमुद्रलङ्घितं महोरगादिनाशितं प्रपञ्चभारहारकं नमामि विघ्नघातकं।
सुधामयूखधारकं विरोधिवर्गदारकं कृपाकटाक्षगोचरं नमामि भक्तनागरम्। अथ श्री बटुकभैरव अष्टोत्तरशतनाम स्तोत्रम्। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् श्मशानवासी मांसासी खरपराशी स्मरान्तकृत् रक्तपः पानपः सिद्ध सिद्धिदः सिद्धिसेवितः कंकालः कामशमनः कलाकाष्ठातनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभिरुरभैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागपाशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकभृत् त्रिवृत्ततनयो डिम्भः शान्तः शान्तजनप्रियः बटुको बहुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतधृक् दृम्भणो मोहनस्तम्भि मारणः क्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो प्रत्यहामुण्डभूषितः बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिसेवितः कामी कलानिधिकान्तः कामिनीवस्कृद्वशी सर्वसिद्धिप्रदो वैद्यः प्रभुर्विष्णुरतीवहि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। अथ श्री कुलदेवी स्तोत्रम्। ॐ नमस्ते श्री कुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतम् त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तुते महादेवप्रियंकरी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतम् चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवम् त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकमिदं पुण्यं नित्यं यः सुकृति पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी श्री शनि हनुमत् भैरव कुलदेव्यार्पणमस्तु।
अथ श्री शनि वज्रपंजर कवचम विनियोगः। ओम अस्य श्री शनैश्चर वज्रपंजर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः श्री कश्यप ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्री शनैश्चर देवतायै नमः हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः। सर्वांगे ध्यानम्। नीलांबरो नीलवपुः किरीटी गृद्धस्थितस्त्राशकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। अथ श्री हनुमद् अष्टकम्। विलोभनीयशेखरं महाप्रतापि वानरं त्रिलोकभक्तरञ्जनं भजे समीरनन्दनं जगज्जनार्चितार्चितं जगज्जनानुमोदितं पुरारिनाम जापकं नमामि रामसेवकं विखण्डितं त्रिपातकं समीरणात्मजातकं विभीषणादिमण्डितं नमामि राममण्डितं कपीशयोगकारकं नखायुधारिघातकं निशाचरादिमारकं नमामि सामगायकं यशोवितानधारिणं प्रचण्डरौद्रलोचनं समस्तकष्टमोचनं नमामि वायुनन्दनं पिशङ्गपुच्छसुन्दरं गदास्त्रधारिवानरं जितेन्द्रियादिवन्दितं नमामि रामपालितं महासमुद्रलङ्घितं महोरगादिनाशितं प्रपञ्चभारहारकं नमामि विघ्नघातकं सुधामयूखधारकं विरोधिवर्गदारकं
कृपाकटाक्षगोचरं नमामि भक्तनागरम्। अथ श्री बटुकभैरव अष्टोत्तर शतनाम स्तोत्रम्। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् श्मशानवासी मांसासी खरपराशी स्मरान्तकृत् रक्तपः पानपः सिद्ध सिद्धिदः सिद्धिसेवितः कंकालः कामशमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभिरुरभैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागपाशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकभृत् त्रिवृत्ततनयो डिम्भः शान्तः शान्तजनप्रियः बटुको बहुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतधृक् दृम्भणो मोहनस्तम्भि मारणः क्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो प्रत्यहामुण्डभूषितः बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिसेवितः कामी कलानिधिकान्तः कामिनीवस्कृद्वशी सर्वसिद्धिप्रदो वैद्यः प्रभुर्विष्णुरतीवहि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। अथ श्री कुलदेवी स्तोत्रम्। ॐ नमस्ते श्री कुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतम् त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तुते महादेवप्रियं करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकमिदं पुण्यं नित्यं यः सुकृति पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी श्री शनि हनुमत् भैरव कुलदेव्यार्पणमस्तु। अथ श्री शनि वज्रपंजर कवचम्
विनियोगः। ॐ अस्य श्री शनैश्चर वज्रपञ्जर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः श्री कश्यप ऋषये नमः। शिरसि अनुष्टुप् छन्दसे नमः। मुखे श्री शनैश्चर देवतायै नमः। हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः। सर्वाङ्गे ध्यानम्। नीलाम्बरो नीलवपुः किरीटी गृद्धस्थितस्त्राशकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरू ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। अथ श्री हनुमद् अष्टकम्। विलोभनीयशेखरं महाप्रतापि वानरं त्रिलोकभक्तरञ्जनं भजे समीरनन्दनं। जगज्जनार्चितार्चितं जगज्जनानुमोदितं पुरारिनाम जापकं नमामि रामसेवकं। विखण्डितं त्रिपातकं समीरणात्मजातकं विभीषणादिमण्डितं नमामि राममण्डितं। कपीशयोगकारकं नखायुधारिघातकं निशाचरादिमारकं नमामि सामगायकं। यशोवितानधारिणं प्रचण्डरौद्रलोचनं समस्तकष्टमोचनं नमामि वायुनन्दनं। पिशङ्गपुच्छसुन्दरं गदास्त्रधारि वानरं जितेन्द्रियादिवन्दितं नमामि रामपालितं। महासमुद्रलङ्घितं महोरगादिनाशितं प्रपञ्चभारहारकं नमामि विघ्नघातकं। सुधामयूखधारकं विरोधिवर्गदारकं कृपाकटाक्षगोचरं नमामि भक्तनागरम्। अथ श्री
बटुक भैरव अष्टोत्तर शतनाम स्तोत्रम्। ओम भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट श्मशानवासी मांसासी खरपराशी स्मरान्तकृत् रक्तपः पानपः सिद्ध सिद्धिदः सिद्धिसेवितः कंकालः कामशमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभिरुरभैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागपाशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्रस् त्रिशिखी च त्रिलोकभृत् त्रिवृत्ततनयो डिम्भः शान्तः शान्तजनप्रियः बटुको बहुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतधृक् दृम्भणो मोहनस्तम्भि मारणः क्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो प्रत्यहामुण्डभूषितः बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिसेवितः कामी कलानिधिकान्तः कामिनीवस्कृद्वशी सर्वसिद्धिप्रदो वैद्यः प्रभुर्विष्णुरतीवहि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। अथ श्री कुलदेवी स्तोत्रम्। ओम नमस्ते श्री कुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिक ज्ञान प्रकाशिनी वंदे श्री कुलपूज्या कुलांबा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्ति समुद्भूता त्वया हि संपूर्ण जगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोस्तुते महादेव प्रियं करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकमिदं पुण्यं नित्यं यः सुकृति पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी श्री शनि हनुमत् भैरव कुलदेव्यार्पणमस्तु। अथ श्री शनि वज्रपंजर कवचं विनियोगः। ओम अस्य श्री शनैश्चर वज्रपंजर कवचस्य
कश्यप ऋषिः अनुष्टुप् छन्दः श्रीशनैश्चर देवता श्रीशनैश्चर प्रीत्यर्थे जपे विनियोगः ऋष्यादिन्यासः श्रीकश्यप ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्रीशनैश्चर देवतायै नमः हृदि श्रीशनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः सर्वाङ्गे ध्यानम् नीलाम्बरो नीलवपुः किरीटी गृद्धस्थितस्त्राशकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। अथ श्री हनुमद् अष्टकम् विलोभनीयशेखरं महाप्रतापि वानरं त्रिलोकभक्तरञ्जनं भजे समीरनन्दनं जगज्जनार्चितार्चितं जगज्जनानुमोदितं पुरारिनाम जापकं नमामि रामसेवकं विखण्डितं त्रिपातकं समीरणात्मजातकं विभीषणादिमण्डितं नमामि राममण्डितं कपीसयोगकारकं नखायुधारिघातकं निशाचरादिमारकं नमामि सामगायकं यशोवितानधारिणं प्रचण्डरौद्रलोचनं समस्तकष्टमोचनं नमामि वायुनन्दनं पिशङ्गपुच्छसुन्दरं गदास्त्रधारिवानरं जितेन्द्रियादिवन्दितं नमामि रामपालितं महासमुद्रलङ्घितं महोरगादिनाशितं प्रपञ्चभारहारकं नमामि विघ्नघातकं सुधामयूखधारकं विरोधिवर्गदारकं कृपाकटाक्षगोचरं नमामि भक्तनागरम्। अथ श्री बटुकभैरव अष्टोत्तरशतनाम स्तोत्रम्।
ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् श्मशानवासी मांसासी खरपराशी स्मरान्तकृत् रक्तपः पानपः सिद्ध सिद्धिदः सिद्धिसेवितः कंकालः कामशमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभिरुरभैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागपाशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकभृत् त्रिवृत्ततनयो डिम्भः शान्तः शान्तजनप्रियः बटुको बहुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतधृक् दृम्भणो मोहनस्तम्भि मारणः क्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो प्रत्यहामुण्डभूषितः बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिसेवितः कामी कलानिधिकान्तः कामिनीवस्कृद्वशी सर्वसिद्धिप्रदो वैद्यः प्रभुर्विष्णुरतीवहि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। अथ श्री कुलदेवी स्तोत्र। ओम नमस्ते श्री कुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिक ज्ञान प्रकाशिनी वंदे श्री कुलपूज्या कुलांबा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्ति समुद्भूता त्वया हि संपूर्ण जगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तुते महादेव प्रियंकरी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकमिदं पुण्यं नित्यं यः सुकृति पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी श्री शनि हनुमत् भैरव कुलदेव्यार्पणमस्तु। अथ श्री शनि वज्रपंजर कवचं विनियोगः। ओम अस्य श्री शनैश्चर वज्रपंजर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता
श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः श्री कश्यप ऋषये नमः। शिरसि अनुष्टुप् छन्दसे नमः। मुखे श्री शनैश्चर देवतायै नमः। हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः। सर्वांगे ध्यानम्। नीलाम्बरो नीलवपुः किरीटी गृद्धस्थितस्त्राशकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरू ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। अथ श्री हनुमद् अष्टकम्। विलोभनीयशेखरं महाप्रतापि वानरं त्रिलोकभक्तरञ्जनं भजे समीरनन्दनं। जगज्जनार्चितार्चितं जगज्जनानुमोदितं पुरारिनाम जापकं नमामि रामसेवकं। विखण्डितं त्रिपातकं समीरणात्मजातकं विभीषणादिमण्डितं नमामि राममण्डितं। कपीशयोगकारकं नखायुधारिघातकं निशाचरादिमारकं नमामि सामगायकं। यशोवितानधारिणं प्रचण्डरौद्रलोचनं समस्तकष्टमोचनं नमामि वायुनन्दनं। पिशङ्गपुच्छसुन्दरं गदास्त्रधारि वानरं जितेन्द्रियादिवन्दितं नमामि रामपालितं। महासमुद्रलङ्घितं महोरगादिनाशितं प्रपञ्चभारहारकं नमामि विघ्नघातकं। सुधामयूखधारकं विरोधिवर्गदारकं कृपाकटाक्षगोचरं नमामि भक्तनागरम्। अथ श्री बटुकभैरव अष्टोत्तरशतनाम स्तोत्रम्। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः
क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् श्मशानवासी मांसासी खरपराशी स्मरान्तकृत् रक्तपः पानपः सिद्धिदः सिद्धिसेवितः कंकालः कामशमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभिरुरभैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागपाशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकभृत् त्रिवृत्ततनयो डिम्भः शान्तः शान्तजनप्रियः बटुको बहुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतधृक् दृम्भणो मोहनस्तम्भि मारणः क्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो प्रत्यहामुण्डभूषितः बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिसेवितः कामी कलानिधिकान्तः कामिनीवस्कृद्वशी सर्वसिद्धिप्रदो वैद्यः प्रभुर्विष्णुरतीवहि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः अथ श्री कुलदेवी स्तोत्रम्। ओम नमस्ते श्री कुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिक ज्ञान प्रकाशिनी वंदे श्री कुलपूज्या कुलांबा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्ति समुद्भूता त्वया हि संपूर्ण जगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोस्तुते महादेव प्रियं करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकमिदं पुण्यं नित्यं यः सुकृति पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी श्री शनि हनुमत् भैरव कुलदेव्यार्पणमस्तु। अथ श्री शनि वज्रपंजर कवचं विनियोगः। ओम अस्य श्री शनैश्चर वज्रपंजर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः
श्रीकश्यप ऋषये नमः। शिरसि अनुष्टुप् छन्दसे नमः। मुखे श्रीशनैश्चर देवतायै नमः। हृदि श्रीशनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः। सर्वाङ्गे ध्यानम्। नीलाम्बरो नीलवपुः किरीटी गृद्धस्थितस्त्राशकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरू ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। अथ श्री हनुमद् अष्टकम्। विलोभनीयशेखरं महाप्रतापि वानरम् त्रिलोकभक्तरञ्जनं भजे समीरनन्दनम्। जगज्जनार्चितार्चितं जगज्जनानुमोदितं पुरारिनामजापकं नमामि रामसेवकं। विखण्डितं त्रिपातकं समीरणात्मजातकं विभीषणादिमण्डितं नमामि राममण्डितम्। कपीसयोगकारकं नखायुधारिघातकं निशाचरादिमारकं नमामि सामगायकम्। यशोवितानधारिणं प्रचण्डरौद्रलोचनं समस्तकष्टमोचनं नमामि वायुनन्दनं। पिशङ्गपुच्छसुन्दरं गदास्त्रधारि वानरं जितेन्द्रियादिवन्दितं नमामि रामपालितम्। महासमुद्रलङ्घितं महोरगादिनाशितं प्रपञ्चभारहारकं नमामि विघ्नघातकम्। सुधामयूखधारकं विरोधिवर्गदारकं कृपाकटाक्षगोचरं नमामि भक्तनागरम्। अथ श्री बटुकभैरव अष्टोत्तरशतनाम स्तोत्रम्। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् श्मशानवासी मांसासी
खरपराशी स्मरान्तकृत् रक्तपः पानपः सिद्धिदः सिद्धिसेवितः कंकालः कामशमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभिरुरभैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागपाशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकभृत् त्रिवृत्ततनयो डिम्भः शान्तः शान्तजनप्रियः बटुको बहुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतधृक् दृम्भणो मोहनस्तम्भि मारणः क्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो प्रत्यहामुण्डभूषितः बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिसेवितः कामी कलानिधिकान्तः कामिनीवस्कृद्वशी सर्वसिद्धिप्रदो वैद्यः प्रभुर्विष्णुरतीवहि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। अथ श्री कुलदेवी स्तोत्र। ओम नमस्ते श्री कुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिक ज्ञान प्रकाशिनी वंदे श्री कुलपूज्या कुलांबा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्ति समुद्भूता त्वया हि संपूर्ण जगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोस्तुते महादेव प्रियंकरी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकमिदं पुण्यं नित्यं यः सुकृति पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी श्री शनि हनुमत् भैरव कुलदेव्यार्पणमस्तु। अथ श्री शनि वज्रपंजर कवचं विनियोगः। ओम अस्य श्री शनैश्चर वज्रपंजर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः श्री कश्यप ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे
श्री शनैश्चर देवतायै नमः। हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः। सर्वांगे ध्यानम्। नीलाम्बरो नीलवपुः किरीटी गृद्धस्थितस्त्राशकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरू ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। अथ श्री हनुमद् अष्टकम्। विलोभनीयशेखरं महाप्रतापि वानरम् त्रिलोकभक्तरञ्जनं भजे समीरनन्दनम्। जगज्जनार्चितार्चितं जगज्जनानुमोदितं पुरारिनामजापकं नमामि रामसेवकं। विखण्डितं त्रिपातकं समीरणात्मजातकं विभीषणादिमण्डितं नमामि राममण्डितम्। कपीशयोगकारकं नखायुधारिघातकं निशाचरादिमारकं नमामि सामगायकम्। यशोवितानधारिणं प्रचण्डरौद्रलोचनं समस्तकष्टमोचनं नमामि वायुनन्दनं। पिशङ्गपुच्छसुन्दरं गदास्त्रधारि वानरं जितेन्द्रियादिवन्दितं नमामि रामपालितम्। महासमुद्रलङ्घितं महोरगादिनाशितं प्रपञ्चभारहारकं नमामि विघ्नघातकम्। सुधामयूखधारकं विरोधिवर्गदारकं कृपाकटाक्षगोचरं नमामि भक्तनागरम्। अथ श्री बटुकभैरव अष्टोत्तरशतनाम स्तोत्रम्। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् श्मशानवासी मांसासी खरपराशी स्मरान्तकृत् रक्तपः पानपः सिद्ध
सिद्धिदः सिद्धिसेवितः कंकालः कामशमनः कलाकाष्ठातनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभिरुरभैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागपाशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकभृत् त्रिवृत्ततनयो डिम्भः शान्तः शान्तजनप्रियः बटुको बहुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतधृक् दृम्भणो मोहनस्तम्भि मारणः क्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो प्रत्यहामुण्डभूषितः बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिसेवितः कामी कलानिधिकान्तः कामिनीवस्कृद्वशी सर्वसिद्धिप्रदो वैद्यः प्रभुर्विष्णुरतीवहि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। अथ श्री कुलदेवी स्तोत्र। ओम नमस्ते श्री कुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिक ज्ञान प्रकाशिनी वंदे श्री कुलपूज्या कुलांबा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्ति समुद्भूता त्वया हि संपूर्ण जगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोस्तुते महादेव प्रियंकरी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकमिदं पुण्यं नित्यं यः सुकृति पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी श्री शनि हनुमत् भैरव कुलदेव्यार्पणमस्तु। अथ श्री शनि वज्रपंजर कवचं विनियोगः। ओम अस्य श्री शनैश्चर वज्रपंजर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः श्री कश्यप ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे
श्री शनैश्चर देवतायै नमः। हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः। सर्वांगे ध्यानम्। नीलाम्बरो नीलवपुः किरीटी गृद्धस्थितस्त्राशकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। अथ श्री हनुमद् अष्टकम्। विलोभनीयशेखरं महाप्रतापि वानरं त्रिलोकभक्तरञ्जनं भजे समीरनन्दनं जगज्जनार्चितार्चितं जगज्जनानुमोदितं पुरारिनाम जापकं नमामि रामसेवकं विखण्डितं त्रिपातकं समीरणात्मजातकं विभीषणादिमण्डितं नमामि राममण्डितं कपीशयोगकारकं नखायुधारिघातकं निशाचरादिमारकं नमामि सामगायकं यशोवितानधारिणं प्रचण्डरौद्रलोचनं समस्तकष्टमोचनं नमामि वायुनन्दनं पिशङ्गपुच्छसुन्दरं गदास्त्रधारिवानरं जितेन्द्रियादिवन्दितं नमामि रामपालितं महासमुद्रलङ्घितं महोरगादिनाशितं प्रपञ्चभारहारकं नमामि विघ्नघातकं सुधामयूखधारकं विरोधिवर्गदारकं कृपाकटाक्षगोचरं नमामि भक्तनागरम्। अथ श्री बटुकभैरव अष्टोत्तरशतनाम स्तोत्रम्। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् श्मशानवासी मांसासी खरपराशी स्मरान्तकृत् रक्तपः पानपः सिद्ध
सिद्धिदः सिद्धिसेवितः कंकालः कामशमनः कलाकाष्ठातनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभिरुरभैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागपाशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकभृत् त्रिवृत्ततनयो डिम्भः शान्तः शान्तजनप्रियः बटुको बहुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतधृक् दृम्भणो मोहनस्तम्भि मारणः क्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो प्रत्यहामुण्डभूषितः बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिसेवितः कामी कलानिधिकान्तः कामिनीवस्कृद्वशी सर्वसिद्धिप्रदो वैद्यः प्रभुर्विष्णुरतीवहि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः अथ श्री कुलदेवी स्तोत्र। ओम नमस्ते श्री कुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिक ज्ञान प्रकाशिनी वंदे श्री कुलपूज्या कुलांबा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्ति समुद्भूता त्वया हि संपूर्ण जगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तुते महादेव प्रियंकरी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकमिदं पुण्यं नित्यं यः सुकृति पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी श्री शनि हनुमत् भैरव कुलदेव्यार्पणमस्तु।